श्रीगणेशाय नमः। अथ श्री अपराजितास्तोत्रम्। ॐ नमो पराजितायै। ॐ अस्या वैष्णव्याः पराया अजिताया महाविद्यायाः वामदेव बृहस्पति मार्कण्डेया ऋषयः गायत्रिष्णुगनुष्टुबृहति छन्दांसि लक्ष्मी नृसिंहो देवता। ॐ क्लीं श्रीं ह्रीं बीजां हूं शक्तिः सकलकामना सिद्ध्यर्थम् अपराजित विद्यामन्त्रपाठे विनियोगः। ॐ नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीम् अपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुस्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम्। ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षायणे क्षीरोदार्णवशायिने शेषभोगपर्यङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे। ॐ वासुदेव शङ्कर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्यकूर्म वाराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम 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 वरद वरद वरदो भव। नमोऽस्तु ते स्वाहा। ॐ असुरदैत्ययक्षराक्षस भूतप्रेतपिशाच कूष्माण्ड सिद्धयोगिनी डाकिनी साकिनी स्कन्दग्रहान् उपग्रहान् नक्षत्रग्रहाश्चान्या हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुशलेन हलेन भस्मीकुरु कुरु स्वाहा। ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंद दामोदर ऋषिकेश केशव सर्वासुरोत्सादन सर्वभूतवशंकर सर्वदुःस्वप्न प्रभेदन सर्वयंत्र प्रभंजन सर्वनागविमर्दन सर्वदेव महेश्वर सर्वबंध विमोक्षण सर्वाहित प्रमर्दन सर्वज्वर प्रणाशन सर्वग्रह निवारण सर्वपाप प्रशमन जनार्दन नमोस्तु ते स्वाहा। विष्णोर्यमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धिर्विष्णोः परमवल्लभा। नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामदुघा वत्स शृणुष्वैतां ब्रवीमि ते। य इमां पराजितां परम वैष्णवीं प्रतिहतां पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति। कीर्तयति वा। न तस्याग्निवायु वज्रो पलाशनिवर्षभयं न समुद्रभयं न ग्रहभयं न चौरभयं न शत्रुभयं न शापभयं वा भवेत्। क्वचिद् रात्र्यन्धकारस्त्रीराजकुल विद्वेषि विषगरगर वशीकरण विद्वेषोच्चाटन वधबन्धन भयं वा न भवेत्। एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः ॐ नमोऽस्तु ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते। पठति सिद्धे जयति सिद्धे स्मरति सिद्धे एकोनाशीतितमे एकाकिनि निश्चेतसि सुद्रुमे सुगन्धे एकान्नसे उमे ध्रुवे अरुन्धति गायत्री सावित्री जातवेदसि मानस्तोके सरस्वती धरणी धारणि सौदामनि अदिति दिति विनते गौरी गान्धारी मातंगी कृष्णे यशोदे सत्यवादिनि ब्रह्मवादिनि काली कपालिनी करालनेत्रे भद्रे निद्रे सत्योपयाचनकरि स्थलगतं जलगतं अन्तरिक्षगतं वामां रक्ष सर्वोपद्रवेभ्यः स्वाहा। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्ध्या च या भवेत्। धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः। भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्यूते नित्यं तस्य जयो भवेत्। शस्त्रं वारयते ह्येषा समरे काण्डदारुणे। गुल्मशूलाक्षिरोगाणां क्षिप्रं नाशयति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम्। इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्कराः। न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः। अग्निर्भयं न वाताच्च न समुद्रान्न वै विषात्। कार्मणं वा शत्रुकृतं वशीकरणमेव च। उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान्। हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चित् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकः पूज्यः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्द कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः। तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्वयह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्मासिकं पाञ्चमासिकं षाण्मासिकं। वातिकपैत्तिकज्वरं श्लेष्मिकं सात्रिपातिकं तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्वयह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। ॐ ह्रीं हन हन काली शर शर गौरी धम धम विद्ये आले ताले माले गंधे बंधे पच पच विद्ये नाशय नाशय पापं हर हर संहारय वा। दुःख स्वप्न विनाशिनि कमलस्थिते विनायकमातः रजनी सन्ध्ये दुन्दुभिनादे मानसवेगे शङ्खिनी चक्रिणी गदिनी वज्रिणी शूलिनी अपमृत्युविनाशिनी विश्वेश्वरि द्रविणि द्राविणि द्रविणि द्राविणि केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मददमनि शबरी किराति मातंगी। ॐ द्रं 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 क्रं क्रं तुरु तुरु ॐ द्रं कुरु कुरु। ये मां द्विषन्ति प्रत्यक्षं परोक्षं वा तान् सर्वान् दम दम मर्दय मर्दय तापय तापय गोपय गोपय पातय पातय शोषय शोषय उत्सादय उत्सादय। ब्रह्माणि वैष्णवी माहेश्वरि कौमारी वाराहि नारसिंही ऐन्द्री चामुण्डे महालक्ष्मी वैनायिकी औपेन्द्री आग्नेयी चण्डी नैरृति वायव्ये सौम्ये ऐशानि ऊर्ध्वमधोरक्ष प्रचण्डविद्ये इन्द्रोपेन्द्र भगिनी। ॐ नमो देवी जये विजये शान्ति स्वस्ति तुष्टि पुष्टि विवर्धिनी कामाङ्कुशे कामदुघे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा। आकर्षणि आवेशनि ज्वालामालिनि रमणि रामणि धरणि धारिणि तपनि तापिनि मदनि मादिनि शोषणि सम्मोहिनि नीलपताके महानीले महागौरि महाश्रिये महाचान्द्रि महाशौरि महामायूरि आदित्यरश्मि जाह्नवी यमघण्टे किणि किणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथा मनीषितं कार्यं तन्मम सिद्ध्यतु स्वाहा। ॐ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ मः स्वाहा ॐ जनः स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा ॐ भूर्भुवः स्वः स्वाहा। यत एवागतं पापं तत्रैव प्रतिगच्छतु स्वाहेत्यों अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्षात् रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः। मूलाधारे न्यसेदेतां तात्रावीनं च संस्मरेत्। नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललजिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः। पाशेन बद्धा तं साध मानवन्तीं तदन्तिके अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धसाधनी स्वाहेति अमोघां पठति सिद्धां श्रीवैष्णवीं श्रीमदपराजिता विद्यां ध्यायेत्। दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद् विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायताम्। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री अपराजिता देव्यार्पणमस्तु। नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीम् अपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुस्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम्। ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षायणे क्षीरोदार्णवशायिने शेषभोगपर्यङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे। ॐ वासुदेव शङ्कर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्यकूर्म वाराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम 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 वरद वरद वरदो भव। नमोऽस्तु ते स्वाहा। ॐ असुर दैत्य यक्ष राक्षस भूत प्रेत पिशाच कूष्माण्ड सिद्ध योगिनी डाकिनी साकिनी स्कंद ग्रहान् उपग्रहान् नक्षत्र ग्रहाश्चान्या हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुशलेन हलेन भस्मीकुरु कुरु स्वाहा। ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंद दामोदर ऋषिकेश केशव सर्वासुरोत्सादन सर्वभूतवशंकर सर्वदुःस्वप्न प्रभेदन सर्वयंत्र प्रभंजन सर्वनागविमर्दन सर्वदेव महेश्वर सर्वबंध विमोक्षण सर्वाहित प्रमर्दन सर्वज्वर प्रणाशन सर्वग्रह निवारण सर्वपाप प्रशमन जनार्दन नमोस्तु ते स्वाहा। विष्णोर्यमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धिर्विष्णोः परमवल्लभा। नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता। पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मता। सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता। सर्वकामदुघा वत्स शृणुष्वैतां ब्रवीमि ते। य इमां पराजितां परम वैष्णवीं प्रतिहतां। पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति वा न तस्याग्निवायु वज्रो पलाशनिवर्षभयं न समुद्रभयं न ग्रहभयं न चौरभयं न शत्रुभयं न शापभयं वा भवेत्। क्वचिद् रात्र्यन्धकारस्त्रीराजकुल विद्वेषि विषगरगर वशीकरण विद्वेषोच्चाटन वधबन्धन भयं वा न भवेत्। एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः ॐ नमोऽस्तु ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते। पठति सिद्धे जयति सिद्धे स्मरति सिद्धे एकोनाशीतितमे एकाकिनि निश्चेतसि सुद्रुमे सुगन्धे एकान्नशे उमे ध्रुवे अरुन्धति गायत्री सावित्री जातवेदसि मानस्तोके सरस्वती धरणी धारणि सौदामनि अदिति दिति विनते गौरी गान्धारी मातंगी कृष्णे यशोदे सत्यवादिनि ब्रह्मवादिनि काली कपालिनी करालनेत्रे भद्रे निद्रे सत्योपयाचनकरि स्थलगतं जलगतं अन्तरिक्षगतं वामां रक्ष सर्वोपद्रवेभ्यः स्वाहा। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्ध्या च या भवेत्। धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः। भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्यूते नित्यं तस्य जयो भवेत्। शस्त्रं वारयते ह्येषा समरे काण्डदारुणे। गुल्मशूलाक्षिरोगाणां क्षिप्रं नाशयति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम्। इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्कराः। न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः। अग्निर्भयं न वाताच्च न समुद्रान्न वै विषात्। कार्मणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान्। हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चित् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्द कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः। तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्वयह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं। तथा चातुर्मासिकं पाञ्चमासिकं षाण्मासिकं वातिकपैत्तिकज्वरं श्लेष्मिकं सात्रिपातिकं तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्वयह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। ॐ ह्रीं हन हन काली शर शर गौरी धम धम विद्ये आले ताले माले गंधे बंधे पच पच विद्ये नाशय नाशय पापं हर हर संहारय वा। दुःख स्वप्न विनाशिनि कमलस्थिते विनायकमातः रजनी सन्ध्ये दुन्दुभिनादे मानसवेगे शङ्खिनी चक्रिणी गदिनी वज्रिणी शूलिनी अपमृत्युविनाशिनी विश्वेश्वरि द्रविणि द्राविणि द्रविणि द्राविणि केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मददमनि शबरी किराति मातंगी। ॐ द्रं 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 क्रं क्रं तुरु तुरु ॐ द्रं कुरु कुरु। ये मां द्विषन्ति प्रत्यक्षं परोक्षं वा तान् सर्वान् दम दम मर्दय मर्दय तापय तापय गोपय गोपय पातय पातय शोषय शोषय उत्सादय उत्सादय। ब्रह्माणि वैष्णवी माहेश्वरि कौमारी वाराहि नारसिंही ऐन्द्री चामुण्डे महालक्ष्मी वैनायिकी औपेन्द्री आग्नेयी चण्डी नैरृति वायव्ये सौम्ये ऐशानि ऊर्ध्वमधोरक्ष प्रचण्डविद्ये इन्द्रोपेन्द्र भगिनी। ॐ नमो देवी जये विजये शान्ति स्वस्ति तुष्टि पुष्टि विवर्धिनी कामाङ्कुशे कामदुघे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा। आकर्षणि आवेशनि ज्वालामालिनि रमणि रामणि धरणि धारिणि तपनि तापिनि मदनि मादिनि शोषणि सम्मोहिनि नीलपताके महानीले महागौरि महाश्रिये महाचान्द्रि महाशौरि महामायूरि आदित्यरश्मि जाह्नवी यमघण्टे किणि किणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथा मनीषितं कार्यं तन्मम सिद्ध्यतु स्वाहा। ॐ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ मः स्वाहा ॐ जनः स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा ॐ भूर्भुवः स्वः स्वाहा। यत एवागतं पापं तत्रैव प्रतिगच्छतु स्वाहेत्यों अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्षात् रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावीनं च संस्मरेत्। नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललजिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्धा तं साध मानवन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां यस्य यस्य वदेन्नाम। जपेन्मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धसाधनी स्वाहेति अमोघां पठति सिद्धां श्रीवैष्णवीं श्रीमदपराजिता विद्यां ध्यायेत्। दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद् विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायताम्। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री अपराजिता देव्यार्पणमस्तु। नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीम् अपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुस्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम्। ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षायणे क्षीरोदार्णवशायिने शेषभोगपर्यङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे। ॐ वासुदेव शङ्कर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्यकूर्म वाराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम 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 वरद वरद वरदो भव। नमोऽस्तु ते स्वाहा। ॐ असुर दैत्य यक्ष राक्षस भूत प्रेत पिशाच कूष्मांड सिद्ध योगिनी डाकिनी साकिनी स्कंद ग्रहान् उपग्रहान् नक्षत्र ग्रहाश्चान्या हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुशलेन हलेन भस्मीकुरु कुरु स्वाहा। ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंद दामोदर ऋषिकेश केशव सर्वासुरोत्सादन सर्वभूतवशंकर सर्वदुःस्वप्न प्रभेदन सर्वयंत्र प्रभंजन सर्वनागविमर्दन सर्वदेव महेश्वर सर्वबंध विमोक्षण सर्वाहित प्रमर्दन सर्वज्वर प्रणाशन सर्वग्रह निवारण सर्वपाप प्रशमन जनार्दन नमोस्तु ते स्वाहा। विष्णोर्यमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धिर्विष्णोः परमवल्लभा। नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता। सर्वकामदुघा वत्स शृणुष्वैतां ब्रवीमि ते। य इमां पराजितां परम वैष्णवीं प्रतिहतां पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति वा न तस्याग्निवायु वज्रो पलाशनिवर्षभयं न समुद्रभयं न ग्रहभयं न चौरभयं न शत्रुभयं न शापभयं वा भवेत्। क्वचिद् रात्र्यन्धकारस्त्रीराजकुल विद्वेषि विषगरगर वशीकरण विद्वेषोच्चाटन वधबन्धन भयं वा न भवेत्। एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः ॐ नमोऽस्तु ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते। पठति सिद्धे जयति सिद्धे स्मरति सिद्धे एकोनाशीतितमे एकाकिनि निश्चेतसि सुद्रुमे सुगन्धे एकान्नसे उमे ध्रुवे अरुन्धति गायत्री सावित्री जातवेदसि मानस्तोके सरस्वती धरणी धारणि सौदामनि अदिति दिति विनते गौरी गान्धारी मातंगी कृष्णे यशोदे सत्यवादिनि ब्रह्मवादिनि काली कपालिनी करालनेत्रे भद्रे निद्रे सत्योपयाचनकरि स्थलगतं जलगतं अन्तरिक्षगतं वामां रक्ष सर्वोपद्रवेभ्यः स्वाहा। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्ध्या च या भवेत्। धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः। भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्यूते नित्यं तस्य जयो भवेत्। शस्त्रं वारयते ह्येषा समरे काण्डदारुणे। गुल्मशूलाक्षिरोगाणां क्षिप्रं नाशयति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम्। इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्कराः। न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः। अग्निर्भयं न वाताच्च न समुद्रान्न वै विषात्। कार्मणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान्। हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चित् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्द कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः। तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्वयह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्मासिकं पाञ्चमासिकं षाण्मासिकं वातिकपैत्तिकज्वरं श्लेष्मिकं सात्रिपातिकं तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्वयह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। ॐ ह्रीं हन हन काली शर शर गौरी धम धम विद्ये आले ताले माले गंधे बंधे पच पच विद्ये नाशय नाशय पापं हर हर संहारय वा। दुःख स्वप्न विनाशिनि कमलस्थिते विनायकमातः रजनी सन्ध्ये दुन्दुभिनादे मानसवेगे शङ्खिनी चक्रिणी गदिनी वज्रिणी शूलिनी अपमृत्युविनाशिनी विश्वेश्वरि द्रविणि द्राविणि द्रविणि द्राविणि केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मददमनि शबरी किराति मातंगी। ॐ द्रं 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 क्रं क्रं तुरु तुरु ॐ द्रं कुरु कुरु। ये मां द्विषन्ति प्रत्यक्षं परोक्षं वा तान् सर्वान् दम दम मर्दय मर्दय तापय तापय गोपय गोपय पातय पातय शोषय शोषय उत्सादय उत्सादय। ब्रह्माणि वैष्णवी माहेश्वरि कौमारी वाराहि नारसिंही ऐन्द्री चामुण्डे महालक्ष्मी वैनायिकी औपेन्द्री आग्नेयी चण्डी नैरृति वायव्ये सौम्ये ऐशानि ऊर्ध्वमधोरक्ष प्रचण्डविद्ये इन्द्रोपेन्द्र भगिनी। ॐ नमो देवी जये विजये शान्ति स्वस्ति तुष्टि पुष्टि विवर्धिनी कामाङ्कुशे कामदुघे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा। आकर्षणि आवेशनि ज्वालामालिनि रमणि रामणि धरणि धारिणि तपनि तापिनि मदनि मादिनि शोषणि सम्मोहिनि नीलपताके महानीले महागौरि महाश्रिये महाचान्द्रि महाशौरि महामायूरि आदित्यरश्मि जाह्नवी यमघण्टे किणिकिणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथा मनीषितं कार्यं तन्मम सिद्ध्यतु स्वाहा। ॐ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ मः स्वाहा ॐ जनः स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा ॐ भूर्भुवः स्वः स्वाहा। यत एवागतं पापं तत्रैव प्रतिगच्छतु स्वाहेत्यों अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्षात् रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः। मूलाधारे न्यसेदेतां रात्रावीनं च संस्मरेत्। नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललजिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः। पाशेन बद्धा तं साध मानवन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धसाधनी स्वाहेति अमोघां पठति सिद्धां श्रीवैष्णवीं श्रीमदपराजिता विद्यां ध्यायेत्। दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद् विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायताम्। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री अपराजिता देव्यार्पणमस्तु। नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीम् अपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुस्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम्। ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षायणे क्षीरोदार्णवशायिने शेषभोगपर्यङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे। ॐ वासुदेव शङ्कर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्य कूर्म वाराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम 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 वरद वरद वरदो भव। नमोऽस्तु ते स्वाहा। ॐ असुर दैत्य यक्ष राक्षस भूत प्रेत पिशाच कूष्मांड सिद्ध योगिनी डाकिनी साकिनी स्कंद ग्रहान् उपग्रहान् नक्षत्र ग्रहाश्चान्या हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुशलेन हलेन भस्मीकुरु कुरु स्वाहा। ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंद दामोदर ऋषिकेश केशव सर्वासुरोत्सादन सर्वभूतवशंकर सर्वदुःस्वप्न प्रभेदन सर्वयंत्र प्रभंजन सर्वनागविमर्दन सर्वदेव महेश्वर सर्वबंध विमोक्षण सर्वाहित प्रमर्दन सर्वज्वर प्रणाशन सर्वग्रह निवारण सर्वपाप प्रशमन जनार्दन नमोस्तु ते स्वाहा। विष्णोर्यमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धिर्विष्णोः परमवल्लभा। नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता। न्यस्ता कर्मणि योजिता। सर्वकामदुघा वत्स शृणुष्वैतां ब्रवीमि ते। य इमां पराजितां परम वैष्णवीं प्रतिहतां पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति वा न तस्याग्निवायु वज्रो पलाशनिवर्षभयं न समुद्रभयं न ग्रहभयं न चौरभयं न शत्रुभयं न शापभयं वा भवेत्। क्वचिद् रात्र्यन्धकारस्त्रीराजकुल विद्वेषि विषगर्गर वशीकरण विद्वेषोच्चाटन वध बन्धन भयं वा न भवेत्। एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः ॐ नमोऽस्तु ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते। पठति सिद्धे जयति सिद्धे स्मरति सिद्धे एकोनाशीतितमे एकाकिनि निश्चेतसि सुद्रुमे सुगन्धे एकान्नशे उमे ध्रुवे अरुन्धति गायत्री सावित्री जातवेदसि मानस्तोके सरस्वती धरणी धारणि सौदामनि अदिति दिति विनते गौरी गान्धारी मातंगी कृष्णे यशोदे सत्यवादिनि ब्रह्मवादिनि काली कपालिनी करालनेत्रे भद्रे निद्रे सत्योपयाचनकरि स्थलगतं जलगतं अन्तरिक्षगतं वामां रक्ष सर्वोपद्रवेभ्यः स्वाहा। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्ध्या च या भवेत्। धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः। भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्यूते नित्यं तस्य जयो भवेत्। शस्त्रं वारयते ह्येषा समरे काण्डदारुणे। गुल्मशूलाक्षिरोगाणां क्षिप्रं नाशयति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम्। इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्कराः। न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः। अग्निर्भयं न वाताच्च न समुद्रान्न वै विषात्। कार्मणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान्। हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चित् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्द कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः। तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्वयह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्मासिकं पाञ्चमासिकं षाण्मासिकं वातिकपैत्तिकज्वरं श्लेष्मिकं सात्रिपातिकं तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्वयह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। ॐ ह्रीं हन हन काली शर शर गौरी धम धम विद्ये आले ताले माले गंधे बंधे पच पच विद्ये नाशय नाशय पापं हर हर संहारय वा। दुःख स्वप्न विनाशिनि कमलस्थिते विनायक मातः रजनी संध्ये दुन्दुभिनादे मानसवेगे शङ्खिनी चक्रिणी गदिनी वज्रिणी शूलिनी अपमृत्युविनाशिनी विश्वेश्वरि द्रविणि द्राविणि द्रविणि द्राविणि केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मददमनि शबरी किराति मातंगी। ॐ द्रं द्रं ज्रं ज्रं क्रं क्रं तुरु तुरु ॐ द्रं कुरु कुरु। ये मां द्विषन्ति प्रत्यक्षं परोक्षं वा तान् सर्वान् दम दम मर्दय मर्दय तापय तापय गोपय गोपय पातय पातय शोषय शोषय उत्सादय उत्सादय। ब्रह्माणि वैष्णवी माहेश्वरि कौमारी वाराहि नारसिंहि ऐन्द्री चामुण्डे महालक्ष्मी वैनायिकी औपेन्द्रि आग्नेयी चण्डी नैर्ऋति वायव्ये सौम्ये ऐशानि ऊर्ध्वमधोरक्ष प्रचण्डविद्ये इन्द्रोपेन्द्र भगिनी। ॐ नमो देवी जये विजये शान्ति स्वस्ति तुष्टि पुष्टि विवर्धिनी कामाङ्कुशे कामदुघे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा। आकर्षणि आवेशनि ज्वालामालिनि रमणि रामणि धरणि धारिणि तपनि तापिनि मदनि मादिनि शोषणि सम्मोहिनि नीलपताके महानीले महागौरि महाश्रिये महाचान्द्रि महाशौरि महामायूरि आदित्यरश्मि जाह्नवी यमघण्टे किणि किणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथा मनीषितं कार्यं तन्मम सिद्ध्यतु स्वाहा। ॐ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ मः स्वाहा ॐ जनः स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा ॐ भूर्भुवः स्वः स्वाहा। यत एवागतं पापं तत्रैव प्रतिगच्छतु स्वाहेत्यों अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्षात् रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः। मूलाधारे न्यसेदेतां रात्रावीनं च संस्मरेत्। नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दंष्टाकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललजिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः। पाशेन बद्धा तं साध मानवन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धसाधनी स्वाहेति अमोघां पठति सिद्धां श्रीवैष्णवीं श्रीमदपराजिता विद्यां ध्यायेत्। दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद् विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायताम्। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री अपराजिता देव्यार्पणमस्तु। नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीम् अपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुस्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम्। ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षायणे क्षीरोदार्णवशायिने शेषभोगपर्यङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे। ॐ वासुदेव शङ्कर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्य कूर्म वाराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम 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 वरद वरद वरदो भव। नमोऽस्तु ते स्वाहा। ॐ असुर दैत्य यक्ष राक्षस भूत प्रेत पिशाच कूष्मांड सिद्ध योगिनी डाकिनी साकिनी स्कंद ग्रहान् उपग्रहान् नक्षत्र ग्रहाश्चान्या हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुशलेन हलेन भस्मीकुरु कुरु स्वाहा। ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंद दामोदर ऋषिकेश केशव सर्वासुरोत्सादन सर्वभूतवशंकर सर्वदुःस्वप्न प्रभेदन सर्वयंत्र प्रभंजन सर्वनागविमर्दन सर्वदेव महेश्वर सर्वबंध विमोक्षण सर्वाहित प्रमर्दन सर्वज्वर प्रणाशन सर्वग्रह निवारण सर्वपाप प्रशमन जनार्दन नमोस्तु ते स्वाहा। विष्णोर्यमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धिर्विष्णोः परमवल्लभा। नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी साक्षात्। सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामदुघा वत्स शृणुष्वैतां ब्रवीमि ते। य इमां पराजितां परम वैष्णवीं प्रतिहतां पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति वा न तस्याग्निवायु वज्रो पलाशनिवर्षभयं न समुद्रभयं न ग्रहभयं न चौरभयं न शत्रुभयं न शापभयं वा भवेत्। क्वचिद् रात्र्यन्धकारस्त्रीराजकुल विद्वेषि विषगर्गर वशीकरण विद्वेषोच्चाटन वधबन्धन भयं वा न भवेत्। एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः ॐ नमोऽस्तु ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते। पठति सिद्धे जयति सिद्धे स्मरति सिद्धे एकोनाशीतितमे एकाकिनि निश्चेतसि सुद्रुमे सुगन्धे एकान्नशे उमे ध्रुवे अरुन्धति गायत्री सावित्री जातवेदसि मानस्तोके सरस्वती धरणी धारणि सौदामनि अदिति दिति विनते गौरी गान्धारी मातंगी कृष्णे यशोदे सत्यवादिनि ब्रह्मवादिनि काली कपालिनी करालनेत्रे भद्रे निद्रे सत्योपयाचनकरि स्थलगतं जलगतं अन्तरिक्षगतं वामां रक्ष सर्वोपद्रवेभ्यः स्वाहा। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्ध्या च या भवेत्। धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः। भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्यूते नित्यं तस्य जयो भवेत्। शस्त्रं वारयते ह्येषा समरे काण्डदारुणे। गुल्मशूलाक्षिरोगाणां क्षिप्रं नाशयति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम्। इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्कराः। न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः। अग्निर्भयं न वाताच्च न समुद्रान्न वै विषात्। कार्मणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान्। हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चित् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्द कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः। तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्वयह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्मासिकं पाञ्चमासिकं षाण्मासिकं वातिकपैत्तिकज्वरं श्लेष्पिकं सात्रिपातिकं तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्वयह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। ॐ ह्रीं हन हन काली शर शर गौरी धम धम विद्ये आले ताले माले गंधे बंधे पच पच विद्ये नाशय नाशय पापं हर हर संहारय वा। दुःख स्वप्न विनाशिनि कमलस्थिते विनायकमातः रजनी सन्ध्ये दुन्दुभिनादे मानसवेगे शङ्खिनी चक्रिणी गदिनी वज्रिणी शूलिनी अपमृत्युविनाशिनी विश्वेश्वरि द्रविणि द्राविणि द्रविणि द्राविणि केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मददमनि शबरी किराति मातंगी। ॐ द्रं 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 क्रं क्रं तुरु तुरु ॐ द्रं कुरु कुरु। ये मां द्विषन्ति प्रत्यक्षं परोक्षं वा तान् सर्वान् दम दम मर्दय मर्दय तापय तापय गोपय गोपय पातय पातय शोषय शोषय उत्सादय उत्सादय। ब्रह्माणि वैष्णवी माहेश्वरि कौमारी वाराहि नारसिंहि ऐन्द्री चामुण्डे महालक्ष्मी वैनायिकी औपेन्द्रि आग्नेयी चण्डी नैर्ऋति वायव्ये सौम्ये ऐशानि ऊर्ध्वमधोरक्ष प्रचण्डविद्ये इन्द्रोपेन्द्र भगिनी। ॐ नमो देवी जये विजये शान्ति स्वस्ति तुष्टि पुष्टि विवर्धिनी कामाङ्कुशे कामदुघे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा। आकर्षणि आवेशनि ज्वालामालिनि रमणि रामणि धरणि धारिणि तपनि तापिनि मदनि मादिनि शोषणि सम्मोहिनि नीलपताके महानीले महागौरि महाश्रिये महाचान्द्रि महाशौरि महामायूरि आदित्यरश्मि जाह्नवी यमघण्टे किणि किणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथा मनीषितं कार्यं तन्मम सिद्ध्यतु स्वाहा। ॐ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ मः स्वाहा ॐ जनः स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा ॐ भूर्भुवः स्वः स्वाहा। यत एवागतं पापं तत्रैव प्रतिगच्छतु स्वाहेत्यों अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्षात् रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः। मूलाधारे न्यसेदेतां तात्रावीनं च संस्मरेत्। नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललजिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात्। त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः। पाशेन बद्धा तं साध मानवन्तीं तदन्तिके अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धसाधनी स्वाहेति अमोघां पठति सिद्धां श्रीवैष्णवीं श्रीमदपराजिता विद्यां ध्यायेत् दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद् विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायताम्। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री अपराजिता देव्यार्पणमस्तु।